प्रिय भक्तों, आज संकष्टी चतुर्थी है, तो आज हम आपको भगवान गणेश का एक ऐसा चमत्कारी मंत्र सुनाने जा रहे हैं, जिस मंत्र का जाप या श्रवण करने से भगवान गणेश जी की कृपा आप पर और आपके परिवार पर बरसती है। और आज संकष्टी चतुर्थी के दिन गणेश जी के मंत्रों का जाप या श्रवण करने से विशेष फल की प्राप्ति होती है। और मेरे प्रिय भक्तों, श्री गणेश जी महाराज के मंत्रों का नियमित 108 बार जाप या श्रवण करने से जातक के सभी दुखों का नाश हो जाता है। और जो भी व्यक्ति संकष्टी चतुर्थी का व्रत करता है उसकी हर समस्या समाप्त हो जाती है और उसे पुत्र और सौभाग्य की प्राप्ति होती है। और गणेश जी महाराज के मंत्रों के श्रवण मात्र से ही नकारात्मकता का प्रभाव दूर होता है और घर में शांति और सुख समृद्धि बनी रहती है। और भगवान गणेश के मंत्रों के प्रभाव से घर में आने वाली हर विपदा समाप्त हो जाती है और व्यक्ति को मनोवांछित फल की प्राप्ति होती है। तो आइए भक्तों, भगवान गणेश के इस महामंत्र का श्रवण कर लेते हैं और हम आशा करेंगे कि आपको इस मंत्र के प्रभाव से शीघ्र ही लाभ होगा। और लेकिन एक बात का ध्यान रहे, इस मंत्र को कम से कम 108 बार या पूरा ही सुने। और अगर आपको वीडियो पसंद आए तो वीडियो को लाइक अवश्य करें और हमारे चैनल को सब्सक्राइब भी जरूर करें और कमेंट में जय श्री गणेश की लिखना ना भूलें। और मंत्र इस प्रकार है। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्य गणपते वर वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः। ॐ श्रीं गं सौभाग्यगणपते वरवर सर्वजनं मे वश्मान्य नमः।